व्याख्या मुद्रां करसरसिजैः पुस्तकं शङ्खचक्रे बिभ्रद्भिन्नस्फटिकरुचिरे पुण्डरीके निषण्णः अम्लानः श्रीरमृतविशदैरंशभिः प्लावयन्माम् आविर्भूयाद्दनघमहिमा मानसे वागधीशः। कृष्णाय वासुदेवाय हरये परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः। संस्कृत शौर्यम् इति आमुखपटले सम्बद्धाः समेऽपि विद्वांसः समेऽपि जिज्ञासवः छात्राः सहृदयाः सज्जनाः एतस्य संस्कृत शौर्यम् इति आमुखपटलस्य संस्थापकः प्रबन्धकश्च डॉक्टर राजकुमारः समेषां स्वागतं वर्तते तस्मिन् महाभाष्यव्याख्याने। अद्य पूर्वम् अदर्शनं लोपः इति सूत्रस्य व्याख्यानं भवति। सिद्धान्तकौमुद्यां लघुसिद्धान्तकौमुद्यां प्रसक्तस्यादर्शनं लोपसंज्ञं स्यात् इति वृत्तिः वर्तते। तो एतस्य सूत्रस्य यः एवं भूतः अर्थः सम्पद्यते प्रसक्तस्यादर्शनं लोपसंज्ञं स्यात् सोऽर्थः किं भाष्यसम्मतो अस्ति वा न वा इति तावत् विचार्यते। भाष्यकारः पूर्वम् इत्थमेव प्रतिपादयति अदर्शनं लोपः इति वर्तते सूत्रम्। अत्र कस्य संज्ञा भवति? शब्दस्य अर्थस्य वा? यतो हि स्वं रूपं शब्दस्य शब्द संज्ञा इति सूत्रं वर्तते। शब्दस्य स्वं रूपं संज्ञी शब्दशास्त्रे या तां विना। तो अत्र अदर्शनं यत् पदं वर्तते तत्र शब्द संज्ञा नास्ति। अस्माद्धेतोः स्वरूपं शब्दस्य शब्द संज्ञा इति सूत्रानुसारेण अत्र अदर्शनम् इति पदस्य लोप संज्ञा विधातव्या। कथं तत्र अविद्यमानस्य प्रसक्तस्य अदर्शनम् इति तत्र उच्यते, अर्थात् अर्थस्य संज्ञा कथं भवितुमर्हति? यथा अग्निर्ढक् इति सूत्रं वर्तते, तो अग्निशब्दादेव ढक् प्रत्ययः भवति। अग्न्यर्थ्यात् या अथवा अग्निपर्यायवाचिनः ये शब्दाः बह्निप्रवृत्तयः पावकप्रवृत्तयः तेभ्यः ढक् प्रत्ययः न भवति। एवमेव अत्रापि अदर्शनं लोपः इत्युच्यते स्वरूपं शब्दस्य शब्दसंज्ञा इति रीत्या अत्र अदर्शन पदस्य लोपसंज्ञा स्यात्। अदर्शनस्य अर्थस्य लोपसंज्ञा न भवितुमर्हति। एतदर्थम् अत्र कश्चन एवं भूतः प्रयत्नः करणीयः येन अर्थस्य इयं संज्ञा स्यात् इति। अतः भाष्यकारः कथयति अर्थस्य संज्ञा कर्तव्या शब्दस्य मा भूत् इति। अत्र प्रश्नः भवति अर्थस्य चेत् तत्र लोपसंज्ञा क्रियते तर्हि अत्र अन्योन्याश्रय दोषः स्यात्। शब्दस्य क्रियते तदा तु तत्र अन्योन्याश्रय दोषः नास्ति। यतो हि यः शब्दः अत्र उल्लिखितः तस्य सः संज्ञा भवति इत्यर्थः। इतरेतराश्रयं च भवति। भाष्यकारः कथयति का इतरेतराश्रयता? का इतरेतराश्रयता इत्यस्य तात्पर्यं वर्तते अत्र इतरेतराश्रय दोषः कथं भवति इति प्रश्नः भवति। अर्थात् अन्योन्याश्रय दोषः कथम् आपतति अत्र। भाष्यकारः समददाति सतो दर्शनस्य संज्ञया भवितव्यं
संज्ञया च अदर्शनम भाव्यते तदेतत् इतरेतराश्रयं भवति इतरेतराश्रयाणि कार्याणि च न प्रकल्पन्ते। अर्थात यदा अदर्शनम भवति तदा तस्य लोप संज्ञा भवति, लोप संज्ञया च अदर्शनम क्रियते। तो यदा अदर्शनम स्यात् तदा लोप संज्ञा स्यात्, यदा संज्ञा भवेत् तदा अदर्शनम स्यात्। एवं रीत्या अत्र अन्योन्याश्रय दोषः आपतति। पूर्वं संज्ञा भवतु पूर्वं लोपो वा भवतु, यदा लोपः स्यात् तदा संज्ञा, यदा संज्ञा स्यात् तदा लोपः। तो एवं भूतः अत्र अन्योन्याश्रय दोषः आपतति। एतस्य समाधानं करणीयम्। यतो हि इतरेतराश्रयाणि कार्याणि च न प्रकल्पन्ते। एतस्य किं तात्पर्यम्? अर्थात इतरेतराश्रय दोषग्रस्तानि यानि शास्त्राणि तानि स्वकार्यं न कुर्वन्ति इत्यर्थः। तेन अदर्शनं लोप इति सूत्रेण लोप संज्ञायाः एव ज्ञानं न स्यात् इत्यर्थः। इति अयं दोषः अत्र आपतति। अपि च यत्र यत्र विधि प्रदेशेषु लोप इति कथनं वर्तते तेन लोपस्य ज्ञानाभावात् तत्र लोपात् लोपरूपं यत् कार्यं तन्न भवेत् इत्यर्थः। तेन तानि सर्वाणि सूत्राणि तत्र व्यर्थानि स्युः। अयं दोषः आपतति। भाष्यकारः एतस्य समाधानं विदधाति। लोप संज्ञायाम् अर्थसतो रुक्तम्। लोप संज्ञायाम् अर्थसतोः उक्तम्। किं तात्पर्य? किम उक्तम्? तत्र अर्थसतोः उक्तम्, अर्थात अर्थस्य तावत् उक्तम्। इति कारणः अर्थ निर्देशार्थे इति। यत्र इति कारणं भवति अर्थस्य तावदुक्तम्, अर्थस्य विषये कथितं वर्तते। यत्र इति कारणं भवति तत्र अर्थस्य ज्ञानं क्रियते। यत्र कुत्रापि इति शब्दस्य ग्रहणं भवति तत्र अर्थस्य ज्ञानं तत्र क्रियते। तेन अर्थस्य ज्ञानं भवति। इति कारणः अर्थ निर्देशार्थे इति तावत् तत्र भाष्ये अन्यत्र उक्तं वर्तते। सतोपि उक्तम्, अर्थात् विद्यमानस्यैव तत्कार्यं भवति। सतः नाम विद्यमानस्य। तो सिद्धं तो नित्य शब्दत्वात्, यतो हि यत्र सिद्धं तो नित्य शब्दत्वात् एवं रूपेण बहुत्र उक्तं वर्तते भाष्ये। तेन विद्यमानस्यापि स्थितिर्जायत एव। नित्याः शब्दाः नित्येषु शब्देषु सतः अदर्शनस्य संज्ञा क्रियते। यतो हि शब्दाः नित्याः। यदा नित्याः शब्दाः तदा कदाचित् ते यत्र उच्चार्यन्ते तत्र तेषां स्थितिः तत्र विद्यमानता वर्तते। यत्र उच्चारणं न भवति तत्र अविद्यमानता वर्तते। तो नित्य शब्देषु सतः अदर्शनं संज्ञा क्रियते। अर्थात नित्य शब्देषु विद्यमानस्य अदर्शनस्य संज्ञा भवति, न संज्ञा अदर्शनं भाव्यते। अत्र पूर्वं संज्ञा भवतु तेन अदर्शनं भवेत् एवं नास्ति। विद्यमानस्य अदर्शनस्य संज्ञा क्रियते। यदा अतएव विद्यमानस्य अदर्शनं स्यात्, प्रसक्तस्य अदर्शनं संज्ञा लोप संज्ञं स्यात्। यस्य किं तात्पर्यं भवति? विद्यमानस्य अदर्शनं लोप संज्ञं स्यात्। लोकेपि तथा दृश्यते। इदं वस्तु न प्राप्नोति, न जाने कुत्र तस्य लोपः सञ्जातः। तो एवं अविद्यमानस्य अदर्शनस्य अविद्यमानस्य अदर्शनस्य विद्यमानस्य अदर्शनस्य यह वस्तु तत्र विद्यते किंतु सह दृष्टिपथि न प्रतिकायते। अदेव तस्य तत्र लोप संज्ञा भवति इत्यर्थः। यतो हि अत्र लोप इति अन्वर्थ संज्ञा लुप्यते अदर्श तत्र दर्शनाभावः विधीयते इति लोपः। अतः लोप इति अन्वर्थ संज्ञा विज्ञानात् अपि अत्र अर्थस्यैव ज्ञानं भवति। अर्थस्यैव इयं संज्ञा क्रियते, न तु शब्दस्य इति ज्ञानं जायते।
न चात्रयम रूपेण तत्र अनुनाश्रय दोषस्य आपत्ति भवति। अत्र अपरः आक्षेपः भवति सर्वप्रसंगस्तु सर्वस्यन्यत्रादृष्टत्वात्। सर्वप्रसंगस्तु भवति सर्वस्य अदर्शनस्य लोप संज्ञा प्राप्नोति। अर्थात यदा एवं स्यात् तदा यत्र यत्र अदर्शनम तस्य सर्वस्य अदर्शस्य लोप इत्येव संज्ञा से। सर्वप्रसंगस्तु भवति सर्वस्य अदर्शनस्य लोप संज्ञा प्राप्नोति। किम कारणम कथम प्राप्नुयात् लोप संज्ञा? तो सर्वस्य अन्यत्र अदृष्टत्वात्। यतो हि सर्वो हि शब्दो यो यस्य प्रयोग विषयः सः ततः अन्यत्र दृश्यते। कारणं किं वर्तते? यस्य शब्दस्य यत्र प्रयोगः तत्र सः शब्दः दृश्यते। यथा घटम आनय अत्र घट शब्दः प्रयुज्यते तर्हि अन्यत्र प्रदेशे यत्र घट शब्दस्य प्रयोगः नास्ति तर्हि स तस्य लोपः संजातः इत्येव लोप रूपा संज्ञा तस्य भविष्यति। सतत अन्यत्र यथा तत्र त्रपुज्जतु इत्यत्र अणः यथा यथा तत्र त्रपु शब्दः जतु शब्दः इत्यत्र अणः अत्र अणः दर्शनं नास्ति तर्हि अणः अत्र दर्शनलोपेति लोप संज्ञा प्राप्नोति। एवं रूपेण अत्र दोषः जायते। तत्र प्रश्नः भवति भवतु नाम तत्र लोप संज्ञा यत् त्रपुजतु शब्दाभ्याम यद्यपि तत्र अण प्रत्ययः न क्रियते तो अण प्रत्ययस्य तत्र अदर्शनात् तत्र लोप संज्ञा भवति चेत् तर्हि का हानि? भवतु नाम लोपः। प्रश्नः भवति तत्र को दोषः? तस्य उत्तरं वार्तिककारः ददाति तत्र प्रत्यय लक्षण प्रतिषेधः। तत्र प्रत्यय लक्षणं कार्यं प्राप्नोति तस्य प्रतिषेधः वक्तव्यः अचोणिति वृद्धि प्राप्नोति। तत्र कारणं यद्यपि लोपे कृते तत्र किमपि कार्यं न भवितुमर्हति इति न वक्तव्यम्। यतो हि अणप्रत्ययस्य लोपः चेत् क्रियते प्रत्यय लोपे प्रत्यय लक्षणे तथा अणप्रत्ययम् आदाय त्रपुज्यतु इत्यत्र अचोणिति सूत्रेण णित् परे अत्र वृद्धि स्यात् तो त्रपौ जतौ इति रूपं स्यात्। अयमेव दोषः। भाष्यकारः तस्य समाधानं वदति नैष दोषः इणित्यङ्गस्य अचो वृद्धिरुच्यते। अर्थात इति णिति प्रत्यये परे यः अंगः तस्य वृद्धिर्भवति। अत्र अंगसंज्ञैव न स्यात्। कथम? यद्यपि प्रत्ययस्य अभावः भवति किन्तु सः प्रत्ययः तत्र तस्मात् शब्दात् विहितः नास्ति। यः प्रत्ययो यस्मात् विहितः तस्मिन् परे तत् यः प्रत्ययः यस्मात् के तदादि शब्दस्वरूपं तस्मिन् अंगं स्यात् इति सूत्रार्थः वर्तते। तो अत्र अंगसंज्ञैव न स्यात्। अंगसंज्ञाभावात् त्रपुजतु इत्यत्र वृद्धि न भवितुमर्हति इत्यादि भाष्यकारः प्रतिपादयति। णित्यस्य अंगस्य अचः वृद्धिरुच्यते यस्मात् प्रत्यय विधि तदादि प्रत्ययंगम भवति। यस्मात् छात्र प्रत्यय विधि न तत्प्रत्यय परतः। अर्थात यत्र प्रत्यय विधि वर्तते प्रत्यय परतः नास्ति। यच्च प्रत्यय परतः न तस्मात् प्रत्यय विधि। अतः अत्र अंगसंज्ञा भी न स्यात्। अंगसंज्ञाभावात् अचोणिति वृद्धिर्न स्यात्। अतः लोप संज्ञायां जातायाम् अपि न कश्चन दोषः। तत्र उच्यते कुपस्तर्हि अदर्शनम्। तत्र अदर्शम लोपः इति लोप संज्ञा प्राप्नोति। यथा क्युप् प्रत्ययः भवति णि प्रत्ययः भवति एतेषां सर्वापहार लोपः जायते। तो सर्वापहार लोपे सति एतेषामपि तत्र अदर्शन लोपः इति सूत्रेण अत्र लोप संज्ञा प्राप्नोति। प्रश्नः भवति तत्र को दोषः? भवतु नाम लोपः। तत्रापि उच्यते तत्र प्रत्ययलक्षण प्रतिषेधः। तत्रापि प्रत्ययलक्षण प्रतिषेधः कथनीयः। तत्र प्रत्ययलक्षणं कार्यं प्राप्नोति
तस्य प्रतिषेधः भवति। तत्र कथं भूतः तत्र कार्यः कथं भूतं कार्यं तत्र प्राप्नोति, तत्र प्रत्ययलक्षणेन क्युप् प्रत्ययम् आदाय ह्रस्वस्य पिति कृति तुक्, यत्र ह्रस्वं भवति तत्र तुक् प्राप्नोति, अतः तत्र प्रतिषेधः वक्तव्यः। अत्रापि समाधानं दीयते, सिद्धं तु प्रसक्ता दर्शनस्य लोपसंज्ञत्वात्। अत्र उच्यते सिद्धमेतत्। कथं सिद्धमेतत्? प्रसक्ता दर्शनम लोपसंज्ञं भवति इति वक्तव्यम्। प्रसक्ता दर्शनम, अते प्रसक्तस्य आदर्शं लोपसंज्ञं स्यात् इति सूत्रार्थात् तत्र वृत्तौ लिखितः वर्तते। तो प्रसक्ता दर्शनम अर्थात शास्त्रात् अर्थात् वा प्रसक्तस्य यत् अदर्शनम, प्रसक्तस्य नाम प्राप्तस्य, उपस्थितस्य, विद्यमानस्य, तो शास्त्रात् अर्थात् वा यत् प्रसक्तं वर्तते तस्य यत् अदर्शनम तस्य लोपसंज्ञा भवति। अत्र कथम् एतस्य ज्ञानं स्यात्? यत् प्रसक्तस्य प्रसक्ता दर्शनं लोकसंज्ञं भवति। भाष्यकारः प्रसक्ता दर्शनं लोकसंज्ञं भवति इति वक्तव्यमिति वक्ति, किन्तु अत्र केवलम् अदर्शनं लोपः इति सूत्रेण प्रसक्ता दर्शनं लोपसंज्ञं भवति, एतस्य अर्थस्य संप्राप्तिः कथं भवितुमर्हति इति प्रश्नः। एतस्य समाधानं भवति, अत्र स्थानेन्तरतमः इति सूत्रेण मण्डूकप्लुति न्यायेन स्थाने इत्यस्य आवृत्तिर्भवति। स्थाने ग्रहणम् अत्र अनुवर्तते, स्थानं च प्रसंगः, तो प्रसंगानां प्रसक्तिः, तो प्रसंगे यददर्शनं तस्य लोप संज्ञा भवति इत्येवम् अर्थः अत्र उपलभ्यते। अत्रापि कश्चन आक्षेपः, यदि प्रसक्ता दर्शनं लोप संज्ञं भवति इत्युच्यते, ग्रामणीः सेनानीः अत्र वृद्धिः प्राप्नोति। अत्र ग्रामणीः, ग्रामं नयेत् इति ग्रामणीः, सेनां नयेत् इति सेनानीः। अत्र ग्रामणीः सेनानीः अत्रापि वृद्धिः प्राप्नोति, यतो हि अत्रापि प्रसक्तत्वं वर्तते। अत्र प्रसक्तत्वस्य सत्वात् अत्रापि तत्र वृद्धिः प्राप्नोति। ग्रामणी इत्यत्र नी घटकस्य ईकारस्य, सेनानी इत्यत्र नी घटकस्य ईकारस्य अत्रापि वृद्धिः प्राप्नोति। तदा उच्यते प्रसक्ता दर्शनं लोपसंज्ञं भवति षष्ठी निर्दिष्टस्य इत्युच्यते। अर्थात प्रसक्ता दर्शनं लोपसंज्ञं भवति, किन्तु अत्र षष्ठी निर्दिष्टस्य प्रसक्ता दर्शनं लोपसंज्ञं भवति। षष्ठी निर्दिष्टस्य यदुच्यते, तत्र कथं षष्ठी निर्दिष्टस्य इत्यर्थस्य प्राप्तिर्भवितुमर्हति। तदा उच्यते अत्र कैयटः अत्र तत्र षष्ठी स्थाने योगा इति सूत्रेण मण्डूकप्लुतिन्यायेन षष्ठी इत्यस्य अत्र ग्रहणं भवति, अनुवर्तनं भवति। तेन षष्ठी निर्दिष्टस्य यत् अदर्शनं तस्य लोप संज्ञा भवति। एवं रूपेण तस्य अर्थस्य प्रश्नः भवति, यदि षष्ठी निर्दिष्टस्य अदर्शनस्य लोप संज्ञा भवति इति उच्यते भवान्, तर्हि चाह लोप एव इत्यवधारणं चादिलोपे विभाषा अत्र लोप संज्ञा न प्राप्नोति। तो चाह लोप एव इत्यवधारणम् इति तत्र चाह एतयोर्लोपः प्रथम वाक्योच्चरितं तिङन्तं नानुदात्तम् अवधारणार्थैक शब्द प्रयोगे सति इति वार्तिकम् आगतं वर्तते। तो तत्र एव शब्दस्य तत्र यत्र चाह लोप, चकारस्य हकारस्य लोपः भवति, एविति अवधारणं, तत्र चादि लोपे विभाषा अत्र लोप संज्ञा न प्राप्नोति, यतो हि यत्र षष्ठी निर्देशः नास्ति। अत्र उच्यते अथ प्रसक्ता दर्शनं लोक संज्ञं भवति इत्युच्यमाने कथम एव एतसिद्ध्यति। अत्र षष्ठी निर्दिष्टस्य यत् उच्यते, तदा
षष्ठी निर्दिष्ट प्रसक्ता आदर्शम लोक संज्ञम भवति यदा इत्थमुच्यते तो एतस्य अर्थस्य सिद्धि कथम भवतुमर्हति यतोहि अत्र चादीनां तत्र शास्त्रात् तत्र तादृशः प्रसङ्गः नास्ति इत्यर्थः। अत्र एतस्य सम्यक् विचारः भाष्यकारः विदधाति को हि शब्दस्य प्रसङ्गः अर्थात् शब्दस्य प्रसङ्गः कथं भवति उच्यते यत्र गम्यते आचार्थः न च प्रयुज्यते अर्थात यत्र तस्य अर्थस्य प्रतीतिः तु भवति किन्तु तस्य अर्थस्य प्रतीतये तस्य शब्दस्य प्रयोगः न क्रियते एवं भूतेषु अस्थरेषु तत्र लोप संज्ञा भवति तदा एतस्य विषये उच्यते अस्तु तर्हि प्रसक्ता दर्शनम लोप संज्ञम भवति इत्येव सूत्रार्थः करणीयः। प्रश्नः भवति भवता एकत्र दोषः दत्तः एतस्मिन् अर्थे ग्रामणीः सेनानीः अत्र वृद्धि प्राप्नोति तदा उच्यते यो अत्र अणः प्रसंगः कृपासौ बाध्यते तात्पर्यं किम् सेनां नयति ग्रामं नयति इति विग्रहे कर्मण्यण् इति सूत्रेण अण् प्रत्ययस्य प्राप्तिः भवति क्युप्च इति सूत्रेण तस्य अपवादत्वात् निषेधं विधाय तत्र क्युप् प्रत्ययः क्रियते तेन अणः अत्र बाधा तस्य लोपं मत्वा प्रत्ययलोप प्रत्ययलक्षणेन तत्र अण् प्रत्ययम् आदाय अचोणिति वृद्धस्य प्राप्तिः अत्र एवं रूपः कश्चन दोषः दत्तः वर्तते किन्तु भाष्यकारः कथयति तस्य तत्र प्राप्तिर्तु भवति किन्तु विधानं न भवति विधानं तु क्युप् प्रत्ययस्य भवति तर्हि प्रत्ययलोप प्रत्ययलक्षणेन क्युप् प्रत्ययस्यैव आनयनं स्यात् न तु अण् प्रत्ययस्य फलतः तत्र वृद्धेः सम्भावनैव नास्ति अतः न कश्चन दोषः फलतः एतस्य सूत्रस्य भाष्यसम्मतः अर्थस्य एव प्रसक्तस्य दर्शनं लोपसंज्ञं स्यात् इति एवं रूपेण बहुशोभनः विचारः भगवता भाष्यकारेण विहितः वर्तते। अधुना अपरं सूत्रं वर्तते प्रत्ययस्य लुक् श्लु लुपः एतस्मिन् सूत्रे विचारः भवति। भवन्तः जानन्त्येव लुक् यत्र प्रत्ययस्य दर्शनं तत्र लुक् श्लु लुक् संज्ञा तस्य अदर्शनस्य भवति प्रत्ययस्य लुक् श्लु लुपः इत्यत्रापि अदर्शनम् इत्यस्य अनुवृत्तिर्भवति तो लुक् श्लु लुप् एतेषां तत्र अनुवृत्तिः क्रियते तो लुक् श्लु लुप् शब्दैः यत् प्रत्ययस्य दर्शनं तस्य क्रमशः लुक् श्लु लुप् इति संज्ञाः भवन्ति। अत्र प्रश्नः भवति प्रत्ययस्य लुक् श्लु लुपः अत्र प्रत्ययस्य किं प्रयोजनं केवलं सूत्रं लुक् श्लु लुपः इति स्यात् अदर्शनम् इत्यस्य अनुवृत्तिर्भवति तो अदर्शनम् अत्र लुक् श्लु लुपः इति संज्ञा स्यात् तत्रापि कस्य अदर्शनस्य लुक् श्लु संज्ञा इति कृत्वा लुक् श्लु लुप् शब्दानाम् अनुवृत्तिं विधाय लुक् श्लु लुप् शब्दैः यत्र अदर्शनं तस्य क्रमशः लुक् श्लु लुप् इति संज्ञाः भवन्ति एवं रूपेण अर्थः स्यात् प्रत्ययग्रहणस्य का आवश्यकता यतोहि तत्र प्रश्नः भवति चेत् प्रत्ययग्रहणं न क्रियते तर्हि प्रत्ययस्य यत् अदर्शनं लुक् श्लु लुप् शब्दैः तस्य लुक् श्लु लुप् संज्ञा भवन्ति इति अर्थः कथम् आगच्छेत् तत्र कारणम् इत्थं वर्तते यत्र लुगादि कार्यं वर्तते यत्र कुत्रापि तत्र सर्वत्र क्वचित् साक्षात् प्रत्ययस्य निर्देशः यथा जुहोत्यादिभ्यः श्लुः अधिप्रवृत्तिभ्यः शपः तत्र लुक् इत्यस्य अनुवृत्तिर्भवति एवं भूतेषु अर्थेषु तत्र
अव्यादाप्सुपः एवं भूतेषु सर्वेषु स्थलेषु तत्र सर्वत्र प्रत्ययस्य कुत्रापि साक्षात् निर्देश यथा अस्माभिः उक्तं ज्योत्यद्यभ्यो श्लुः इत्यत्र साक्षात् निर्देशः वर्तते। एवं जनपदे लुप्, अत्र लुप् इत्यस्य तत्र साक्षात् निर्देशः, अत्र तु लुप् इत्यस्य नास्ति किन्तु तत्र प्रत्ययः आगच्छति तत्र। एवं यत्र साक्षात् निर्देशः प्रत्ययस्य नास्ति तत्र तस्य अनुवर्तनं भवति प्रत्ययस्य। यत्र अनुवर्तनमपि नास्ति अथ च तत्र प्रत्ययस्य ग्रहणमपि नास्ति तत्र सामर्थ्यात् प्रत्ययस्य तत्र ग्रहणं क्रियते। फलतः सर्वत्र प्रत्ययस्य लाभः स्वयमेव स्यात्। प्रत्ययग्रहणस्य अत्र आवश्यकता नास्ति इति प्रत्ययग्रहणं किमर्थम् इत्यस्य तात्पर्यम् आयाति। आर्तिककारः वदति लुमति प्रत्ययग्रहणम् अप्रत्यय संज्ञा प्रतिषेधार्थम्। लु अस्ति यस्मिन् तत् लुमत्, लुमान् इत्यर्थः। अत्र लुक् इत्यत्रापि लु वर्तते, श्लु इत्यत्रापि लु वर्तते, लुप् इत्यत्रापि वर्तते। अतः लुमत् इति शब्देन एतेषां त्रयाणामपि ग्रहणं भवति। तो लुमति प्रत्ययग्रहणं क्रियते, अतः लुक् श्लु लुप् विषये प्रत्ययग्रहणं क्रियते। कथं? तत्र प्रत्ययस्यैव यत्र अदर्शनं तत्रैव एताः संज्ञाः स्युः, अप्रत्ययस्य यत्र अदर्शनं तत्र एताः संज्ञाः न भवन्ति। एतदर्थं तत्र प्रत्ययग्रहणम् आवश्यकम्। प्रश्नः भवति किं प्रयोजनं तत्र स्यात्? उच्यते प्रयोजनं तद्धित लुक् कंसीय परशब्दयोर्लुकि च गो प्रकृति निवृत्त्यर्थम्। अर्थात प्रयोजनं भवति तद्धित लुक् इति विषये, कंसीय परशब्दयोर्लुक् विषये, गो प्रकृति निवृत्त्यर्थ विषये। एतेषु स्थलेषु अत्र प्रत्ययग्रहणस्य प्रयोजनं भवति। तद्धित लुक् गो निवृत्त्यर्थम्, कंशीय परशब्दयोश्च लुक् प्रकृति निवृत्त्यर्थम्, लुक् तद्धिलिति गोरपि लुक् प्राप्नोति प्रत्ययग्रहणात् न भवति। तत्र गो शब्दस्य यदा गो शब्दस्य तत्र गोस्तिरूपसर्जनस्य सूत्रेण ह्रस्वः भवति तत्र प्रत्ययस्य लोपः अपि प्राप्नोति। तत्र यथा पंचेन्द्र गौ इत्यादि स्थलेषु तत्र स्त्रीप्रत्ययस्य लुक् भवति, तत्रैव गोर तद् लुकि इति सूत्रेण एक सूत्रं वर्तते गोर तद् लुक् इत्यत्र गोर अपि लुकि कृते पंचगो इत्यादौ गो शब्दान्तत्वात् उस भावात् तत्र समासान्त अतद्धिलुक् इति प्रतिषेधः अनर्थकः स्यात् इति तत्र प्रश्नः भवति। तदा उच्यते कृते समासान्ते लुक् स्यात् इति अर्थवाने प्रतिषेधः एवं रूपेण कश्चन विचारः अत्र जातः वर्तते। तो गोर तद्धिति लुक् इति सूत्रेण गो शब्दस्य लोपः प्राप्नोति, प्रत्ययग्रहणात् न भवति, तो प्रत्ययस्य लोपः नास्ति। एवं कंसीय परशब्दयोर्ययोः लुक् च इति सूत्रं वर्तते। तो एतत् सूत्रं किं करोति तावत् विचार्यते। अत्र कंसीय परशब्दयोर् ययोः लुक् च इति सूत्रं कंसीय शब्दात् परशब्द शब्दात् तत्र यय क्रमशः यय प्रत्ययस्य अय प्रत्ययस्य विधानं करोति, अथवा क्रमशः छ प्रत्ययस्य यत् प्रत्ययस्य लोपं विदधाति। अत्र कंसीय इति शब्दः परशब्द इति शब्दः कथं सिद्ध्यति, अर्थात कंसीय शब्दात् कथं छ प्रत्ययः एवं परशब्द शब्दात् कथं तत्र यत् प्रत्ययः इति विषये तावत् विचारणीयं वर्तते। अत्र तद्धित छयद् विधि प्रकरणं यत्र वर्तते तत्र सूत्रं वर्तते तस्मै हितम्। तो एवं कंसाय हितम् इति विग्रहे तस्मै इत्यनेन
तस्मै हितम् इति सूत्रेण अत्र छ प्रत्ययः भवति तेन कंसीयः इति शब्दः जायते। अत्र परोक्ष शब्दः हेतु हि उकारान्तः उगवादिभ्यो यत् इति सूत्रेण अत्र यत् प्रत्यय कृते सति परशब्द इति शब्दः भवति। तत्र कंसीय शब्दात् अत्र कंसीयस्य विकारः परशब्दस्य विकारः इत्यर्थे कंसीय परशब्द यय लुक्ष इस सूत्रेण क्रमशः यय प्रत्ययस्य अय प्रत्ययस्य विधानं भवति। कंसीय शब्दात् विहितः यः छ प्रत्ययः परशब्द शब्दात् विहितः यः तत्र यत् प्रत्ययः तस्य तयोः प्रत्ययोः लुक् भवति। तो तेर अत्र कांस्यं पार्श्वः तत् पार्श्वः इति रूपं निष्पद्यते। तो अत्र किं स्यात् अत्र प्रकृतेरपि लुक् प्राप्नोति। यतो हि सूत्रं किं कथयति कंसीय परशब्दयोर् ययोः लुक्। तो अत्र यः प्रत्ययः अय प्रत्ययः भवति लुक् भवति। तो अत्र प्रकृतेरपि लुक् स्यात्। यदा प्रत्ययग्रहणं क्रियते तर्हि केवलं प्रत्ययस्य लुक् भवति तत्र प्रकृतेर्लुक् न भवति इत्यर्थः। तो एवं अत्र विचारः सञ्जातः। अत्र भाष्यकारः यत् अयं विचारः अत्र सञ्जातः तस्मिन् विषये कथयति। भवान् तत्र पूर्वं कथितवान् यत् गोरतद्धितलुक् इत्यत्र गो शब्दस्य लोपस्य यः प्रसङ्गः सः उचितः नास्ति। यत्र गो शब्दस्य लोपः न भवितुमर्हति। अत्र एवं प्रश्नः जायते यत् गो शब्दस्य लोपस्य विषये संज्ञा शङ्का वर्तते तः शोभना नास्ति। अत्र गो शब्दस्य लोपः न भवितुमर्हति। अत्र एवं भूतः कश्चन विचारः अत्र आयाति इति भाष्यकारः अत्र समादधाति। तत्र विचार्यते यतो हि अत्र यत् सूत्रं वर्तते गोरतद्धिति लुकि तत् किं करोति तावत् विचारणीयं वर्तते। एतत् सूत्रं तत्र अतद्धिति लुकि विषये गो शब्दस्य लोपं विदधाति इति तत्र विचारः भवति। तत्र एवं सूत्रार्थः वर्तते तत्र कथयामि तावत्। तत्र गोन्तात् तत्पुरुषाट् समासान्तो न तद्धिति लुकि। अत्र पंचगवधनः इति सूत्रं वर्तते। अत्र गोरतद्धिति लुकि इति सूत्रं गोन्तात् तत्र तत्पुरुषात् तत्र टच् समासान्तं प्रत्ययं विदति यदा तद्धिति लुकि न भवति। अत्र तद्धिति लुकि कथं तत्र गोशब्द समासान्त अत्र टच् प्रत्ययः भवति। तो अत्र गोशब्दस्य लुक् कथं स्यात्
अत्र लुक विषये अत्र स्थितिः वर्तते। तत्र भाष्यकारः कथयति गो निवृत्त्यर्थेन तावन्नार्थः योग विभागात् सिद्धं भवति। अत्र योग विभागः करिष्यते। तो गोस्त्र्योर उपसर्जनस्य इति सूत्रं वर्तते। तर्हि गोर उपसर्जनस्य गो अन्तस्य प्रातिपदिकस्य उत्सर्जनस्य ह्रस्वः भवति। ततः स्त्रियाः स्त्री प्रत्यान्तस्य प्रातिपदिकस्य उपसर्जनस्य ह्रस्वः भवति। ततो लुक् तद्धित लुक् इति स्त्रिया इति वर्तते गोरिति निवृत्तम्। तात्पर्यं किम् अत्र वर्तते? यतो गोस्त्र्योर उपसर्जनस्य अस्ति तत्र गो शब्दस्य उपसर्जन गो शब्दस्य स्त्री प्रत्ययान्तस्य च तत्र ह्रस्वः भवति। पंचगुः इति रूपम् अत्र वर्तते। पंचगावः यस्य असौ पंचगुः इत्यत्र ह्रस्वः भवति। अत्रापि गो शब्दस्य निवृत्तेन गोर तद्लुक् इति सूत्रेण यः अत्र तद्धित प्रत्ययः तस्य लुक् भवति। तो एतस्मिन् विषये तत्र गो लुक विषय अर्थात गो ह्रस्व विषय तादृशं प्रयोजनं दत्तं। तत्र गो लुक विषय प्रयोजनं नास्ति इति विचारः अत्र पूर्वमपि आगतः प्रदीप ग्रन्थे। अत्र भाष्यकारः तस्य विषये तत्र योग विभागं विधाय तस्य समाधानं विदधाति। यत् गोरूपसर्जनस्य इति एकः योगः यस्य अर्थः भवति गोन्तस्य प्रातिपदिकस्य उपसर्जनस्य ह्रस्वः भवति। द्वितीयः योगः भवति स्त्रियः इति। तत्र उपसर्जनस्य इत्यस्य द्वितीय योगे अनुवृत्तिर् भवति प्रथम योगस्य। तेन स्त्री प्रत्यान्तस्य प्रातिपदिक उपसर्जनस्य ह्रस्वः भवति। ततः तद्लुक् तद्धित लुक् इति सूत्रं वर्तते। तेन स्त्री प्रत्ययस्य लुक् भवति। तो अत्र गो शब्दः अत्र स्त्रीलिङ्गः जायते। यतो हि गो शब्दः पुल्लिङ्गो वर्तते स्त्रीलिङ्गो वर्तते। तो स्त्रियं मत्वा तस्य लोपः भवितुम् अर्हेत्। तत्र अत्र भाष्यकारः कथयति कि लुक् तद्धित लुक् इत्यत्र स्त्रियः इत्यस्य तु अनुवृत्तिर्भवति किन्तु गो इति शब्दस्य निवृत्तिर्भवति। तेन गो शब्दस्य लुक् न भवति। अन्यथा किं स्यात्? अत्र लुक् तद्धित लुक् इति स्त्री शब्दस्य स्त्री अर्थात् स्त्री प्रत्ययस्य गो शब्दस्य च लुक् स्यात्। यतो लुक् तद्धित लुक् इति सूत्रे गोस्त्रूपसर्जनस्य उभयोः तत्र अनुवृत्तिः भवितुमर्हेत् इति कथनस्य आशयः। तेन अत्र गो शब्दस्य लोपः भवितुम् अर्हति। किन्तु अत्र भाष्यकारः कथयति गोस्त्रूपसर्जनस्यत्र गोरूपसर्जनस्य इति एकः योगः स्त्रियः इति द्वितीयः योगः। अत्र स्त्रियः द्वितीय योगस्य लुक् तद्धित इति अनुवृत्तिर्भवति। गो शब्दस्य अनुवृत्तिर्न भवति। फलतः गो शब्दस्य लोपः एव न प्राप्नोति। अतः प्रत्ययग्रहणाभावेपि गो इति विषये न कश्चन दोषः इति प्रथमं तत्र प्रयोजस्य निराकरणं जातम्। द्वितीयं वर्तते कंसीय परशब्दयोर् विशिष्ट निर्देशः सिद्धम्। अत्र कंसीय परशब्द इति शब्दयोः सूत्रे निर्देशः वर्तते कंसीय परशब्दयोर् ययोः लुक् च इति। तो विशिष्ट निर्देशस्य शब्दात् कंसीय परशब्दयोर् ययोः भवतः। अत्र कंसीय शब्दात् परशब्द शब्दात् अत्र क्रमशः य प्रत्ययस्य अय प्रत्ययस्य तत्र विधानं भवति। क्रमशः छ प्रत्ययस्य यत् प्रत्ययस्य च लुक् भवति। तो विशिष्टस्य निर्देशात् अत्रापि तस्यैव ग्रहणं भवति यस्य उल्लेखः वर्तते। अतः कंसीय शब्दस्य परशब्द शब्दस्य तत्र लोपः एव न स्यात्। लोप तत्र अनेन सूत्रेण अपितु तस्मात् विहितः यः छ प्रत्ययः यत् प्रत्ययः तस्यैव लुक् भवति अनेन निर्दिष्टं भवति। अन्यथा तत्र ययोः प्रत्यययोः विधानस्य व्यर्थता स्यात्। स च अवश्यं विशिष्ट निर्देशः कर्तव्यः। अर्थात् कंसीय परशब्दयोर् ययोः लुक् च इति सूत्रे यः विशिष्टः निर्देशः प्रकृत्योः वर्तते सः निर्देशः अवश्यमेव करणीयः। तेन छ यतौ इत्येव एनयोः एव लोपः भवति अन्यस्य लोपः न भवति। एवं रूपेण अत्र विचारः। क्रियमाणेऽपि वै प्रत्ययग्रहणे उकार सकारयोर् मा भूत्। अर्थात प्रत्ययग्रहणे क्रियमाणेऽपि तत्र परोक्षि इत्यत्र उकारस्य एवमेव तत्र उकार सकारोर् मा भवतु। अर्थात उकारस्य सकारस्य लोपः मा भवेत्।
उकार सकार से लोप से प्रसंग कथम आगच्छति यतो हि कंस शब्द अथ च पर शब्द तो कमे सह इति कंस कम धातो सौ प्रत्यय कृते सति कंस इति शब्द निष्पद्यते परान श्रीणात इति विग्रहे अत्र पर पूर्वक श्री धातो उ प्रत्यय कृते सति परशु शब्द निष्पद्यते तो अत्र क्रियमाणे प्रत्यय ग्रहणे यदा प्रत्यय ग्रहण क्रियते तदा अत्र कंस शब्द से यह सकार तस्य लोपः स्यात् तो सोपि प्रत्यय परशु इत्यत्र उकार प्रत्यय वर्तते तस्य लोपः स्यात् तर्हि अनयोः प्रयोगयोः सिद्धिरेव न स्यात् तदा उच्यते नायं दोषः यतो हि एतौ शब्दौ अव्युत्पन्नौ वर्तेते कथम अव्युत्पन्नौ वर्तेते यदा कम धातु स प्रत्यय परपूर्वक श्री धातु उ प्रत्यय तदा तो तत्र एतौ अव्युत्पन्नौ प्रातिपदिकौ अव्युत्पन्नौ शब्दौ कथम भवतः तत्र उच्यते उणादयो अव्युत्पन्नानि प्रातिपदिकानि अर्थात उणादयः अर्थात उण आदि गणे निष्पन्ना ये शब्दा ते अव्युत्पन्नाः मन्यन्ते अतएव अव्युत्पन्नानि प्रातिपदिकानि भवन्ति तो स एषः अनन्यार्थः विशिष्ट निर्देशः कर्तव्यः प्रत्ययग्रहणं वा कर्तव्यम् अत्र प्रश्नः भवति किं करणीयम् अत्र अर्थात अत्र अनन्यार्थः विशिष्ट निर्देशः कश्चन करणीयः अथवा प्रत्ययस्य लुक् लुपः इत्यत्र प्रत्ययग्रहणं वा करणीयम् किं करणीयम् अत्र भाष्यकारः कथयति उक्तं वा अर्थात एतस्य विषये अन्यत्र प्रतिपादितं वर्तते किं प्रतिपादितं वर्तते किमुक्तं ज्ञा प्रातिपदिकग्रहणम् अंग भ पद संज्ञार्थम यच्छयोश्च लुगर्थम अर्थात ज्ञा प्रातिपदिकग्रहणं यत्र वर्तते तत्र अंग संज्ञार्थम वर्तते भ संज्ञार्थम वर्तते पद संज्ञार्थम वर्तते अतः अत्र छ प्रत्यय से य प्रत्यय से लुगर्थम एव एतत् प्रत्यय ग्रहणम अत्र मन्यते इति उक्तम वर्तते षष्ठी निर्देशार्थम तो षष्ठी निर्देशम तर्हि प्रत्यय ग्रहणम कर्तव्यम अर्थात यद्यपि एतानि प्रयोजनानि यानि दत्तानि तानि सर्वाणि निराकृतानि सन्ति तर्हि किमर्थम अत्र प्रत्यय ग्रहणम तत्र उच्यते षष्ठी निर्देशार्थम तर्हि प्रत्यय ग्रहणम करणीयम् षष्ठी निर्देशो यथा प्रकल्पेत षष्ठी निर्देश प्रकल्प यथा स्यात् तत्र उच्यते अनिर्देशे हि षष्ठ्यर्थः अप्रसिद्धि अर्थात यदा षष्ठ्यः निर्देशः तत्र प्रत्ययग्रहणं न क्रियते तर्हि अक्रियमाणे हि प्रत्ययग्रहणे षष्ठ्यर्थस्य अप्रसिद्धिः स्यात् षष्ठ्यर्थस्य प्रसिद्धिः न भवितुमर्हति कस्य षष्ठ्यर्थस्य अप्रसिद्धिः स्यात् स्थाने योगत्वस्य तो स्थाने योगत्व रूपः यः षष्ठ्यर्थः तस्य अप्रसिद्धिः स्यात् इत्युच्यते तत्र पुनः प्रश्नः भवति क पुनः ई षष्ठी निर्देशार्थेन अर्थः प्रत्ययग्रहणेन अर्थात अत्र प्रत्ययग्रहणे षष्ठी निर्देशार्थेन यत् प्रयोजनं दत्तं वर्तते तस्य किं प्रयोजनं वर्तते यतो हि यावता सर्वत्रैव षष्ठ्युच्चार्यते यत्र यत्र प्रत्ययग्रहणं भवति तत्र षष्ठ्याः उच्चारणं भवति यथा अणयोः तद्राजस्य ययोः शपः एव रूपेण सर्वत्र यत् प्रत्यय निर्देशः तत्र षष्ठी निर्देशः भवति अर्थात प्रत्ययम् उद्देश्य यत् यत् किमपि कार्यं क्रियते सर्वत्र षष्ठ्याः निर्देशः वर्तत एव इति तात्पर्यम् तदा उच्यते न इह न काचित् षष्ठी जनपदे लुप् अत्रापि लुप् इति वर्तते किन्तु अत्र षष्ठ्याः निर्देशानां सप्तम्यन्ते निर्देशः वर्तते तदा उच्यते अत्रापि प्रकृतं प्रत्ययग्रहणम् अनुवर्तते अर्थात अत्रापि प्रकृतम अर्थात प्रकरणे यत् प्रत्ययस्य तत् स निर्देशः वर्तते तस्य प्रत्ययस्य तत्र अनुवृत्तिर्भवति अर्थात जनपदवाचिनः शब्दात् विहितः यः प्रत्ययः तस्य लुप् भवति इत्यर्थः एवं प्रकृतस्य प्रकृतता अनुवर्तते क प्रकृतम् अनुवर्तते
प्रत्ययः परश्च। अत्र प्रत्ययः परश्च इति तत्र प्रत्ययस्य निर्देशावर्तस्य अनुकर तत्र अनुवृत्तिर्भवति। तदा उच्यते तद वै प्रथमा निर्दिष्टम षष्ठी निर्देशेन च हि अर्थः। अर्थात प्रत्ययः परस्य इत्यत्र तु प्रथमान्तत्वेन प्रत्ययः इत्यस्य निर्देशः परस्य इत्यस्य निर्देशः वर्तते, अत्र षष्ठी निर्देशेन प्रयोजनं वर्तते। तदा उच्यते ज्ञाप प्रातिपदिका इत्येषा पंचमी प्रत्यय इति प्रथमायाः षष्ठीं प्रकल्पयसि। यतो हि ज्ञाप प्रातिपदिकस्य अधिकारः वर्तते। ज्ञाप प्रातिपदिकात् इत्यत्र पंचमी निर्देशः वर्तते। तो यत्र पंच तत्स्मात् द्वितीयतरस्य इति सूत्ररीत्या अत्र यत् प्रथमान्तं पदम् अनुवृत्तं वर्तते तत् षष्ठ्यान्तं विधीयते। तेन ज्ञाप प्रातिपदिकात् विहितस्य प्रत्ययस्य लुप् एव रूपेण तत्र षष्ठ्याः स्वरूपम् अत्र गच्छति। तदा उच्यते तत्र प्रत्यय विधि विषये तत्र षष्ठी प्रकल्पकत्वं न भवति। कथं भवान् अत्र वदति षष्ठी प्रकल्पकत्वं? तदा उच्यते न च प्रत्यय विधौ पंचम्याः प्रकल्पिका भवन्ति। तत्र उच्यते नायं प्रत्यय विधि विहितः प्रत्ययः प्रकृतश्चानुवर्तते। अर्थात यत्र साक्षात् प्रत्यय विधानं भवति तत्र षष्ठ्याः प्रकल्पकत्वं तत्र न भवति, किन्तु यत्र तत्र साक्षात् विधानं नास्ति, केवलं तस्य प्रत्ययस्य उल्लेखः वर्तते, तत्र भवितुम् अर्हति। अतएव विहितः प्रत्ययः प्रकृतश्चानुवर्तते। यस्य प्रत्ययस्य तत्र विधानं जातं तदेव स एव प्रत्ययः अत्र अनुवर्तते इति तत्र दोषः नास्ति। अपि च एतस्य भिन्नमपि प्रयोजनं भाष्यकारः अत्र प्रस्तौति। सर्वादेशार्थं वा वचन प्रामाण्यात्। अर्थात सर्वादेशार्थं सर्वस्य प्रत्ययस्य लुक् भवति अदर्शनं भवति एतदर्थम् अत्र प्रत्ययग्रहणं क्रियते। तात्पर्यं किम्? सर्वादेशार्थं तर्हि प्रत्ययग्रहणं कर्तव्यं। लुक् श्लु लुपः सर्वादेशाः यथा स्युः। अर्थात लुक् श्लु लुपः एते सर्वादेशाः स्युः। अर्थात कृत्स्नस्य प्रत्ययस्य लोपः भवति लुक् श्लु लुप् शब्दैः एवं रूपेण विधानार्थम् अत्र प्रत्ययग्रहणं क्रियते। अत्र पुनः अपि समाधानं भवति। अथ क्रियमाणे प्रत्ययग्रहणे कथमिव लुक् श्लु लुपः सर्वादेशाः लभ्याः। अर्थात यदि प्रत्ययग्रहणं भवति तो लुक् श्लु लुपः एते सर्वादेशाः भवन्ति, एतेषाम् अन्त्यस्य लोपः न भवति। यतो हि अलुन्त्यस्य सूत्रस्य प्रवृत्तिः स्यात्, तेन अन्त्यस्य लोपः स्यात्, सर्वस्य लोपः न स्यात्। तो कथं तत्र प्रत्ययग्रहणे करणेपि तत्र सर्वस्य लोपः भवति? तदा उच्यते वचन प्रामाण्यात्। प्रत्ययग्रहण सामर्थ्यात् अत्र सर्वस्य प्रत्ययस्य लोपः भवति। तदा उच्यते एतदपि नास्ति प्रयोजनम्। अर्थात यत् प्रयोजनं प्रत्ययग्रहणे भवता अत्र दत्तं वर्तते एतदपि प्रयोजनम् उचितं नास्ति। तर्हि किं कथं नास्ति? भाष्यकारः प्रतिपाद्यते आचार्य प्रवृत्तिर्ज्ञाप्यते। अत्र आचार्य पदेन भगवतः पाणिनेः ग्रहणं वर्तते। आचार्य प्रवृत्तिर्ज्ञापयति लुक् श्लु लुपः सर्वादेशाः भवन्ति यदयं लुगवा दुह दीह लिह गुवात्मे पदे दन्ते इति लोपे प्रकृतिं लुकं शास्ति। अत्र दुह दीह लिह गुह आत्मे पदे दन्ते इत्यत्र लोपे इति प्रकृते लुकं यत् शास्ति तेन ज्ञायते यत् लुक् श्लु लुपः एते सर्वादेशाः भवन्ति। तो अनया रीत्या स्वयमेव सर्वादेशत्वम् एतेषां साधितं प्रत्ययग्रहणं विनापि तर्हि प्रत्ययग्रहणं किमर्थम्? अयं प्रश्नः असमाहित एव तिष्ठति। भाष्यकारः कथयति उत्तरार्थं तु उत्तरार्थं तर्हि प्रत्ययग्रहणं कर्तव्यम्। उत्तरसूत्रं वर्तते प्रत्ययलोपे प्रत्ययलक्षणम् इत्यस्मात् सूत्रात् वर्तते। तर्हि तत्र प्रत्ययग्रहणार्थम् अत्र प्रत्ययग्रहणम् आवश्यकम्। क्रियते तत्र प्रत्ययलोपे प्रत्ययलक्षणम् इति। तत्र उच्यते प्रत्ययलोपे प्रत्ययलक्षणम् इत्यत्र तु प्रत्ययलक्षणम् इत्यत्र प्रत्ययग्रहणं क्रियते एव। किमर्थं तत्र अनुवृत्त्यर्थम् अत्र प्रत्ययग्रहणं क्रियते इति प्रश्नः।
तदा उच्यते द्वितीयं कर्तव्यं, द्वितीयं प्रत्ययग्रहणं तत्र कर्तव्यं। किं प्रयोजनं स्यात्? कृत्स्न प्रत्यय लोपे प्रत्यय लक्षणं यथा सात् एकदेश लोपे मा भूत्। अर्थात यत्र समस्तस्य प्रत्ययस्य लोपः वर्तते अदर्शनं वर्तते तस्यैव लुप् इति संज्ञा भवति। यत्र केवलम् एक भागस्य कुत्रापि लोपः वर्तते तत्र तथा न भवति। तो आघ्नीतो सम्रायस्पोषेण ज्ञीयः एवं अत्र आघ्नीत्यत्र परत्वात् उपधा लोपे कृते पुनः प्रसंगेन अनुनासिक लोपः अत्र भवति। तेन अत्र प्रत्ययस्य केवल एक भागस्य लोपः वर्तते अतः प्रत्ययलोप प्रत्ययलक्षण इत्यादि प्रवृत्तित्र न जायते। एवं रूपेण उत्तरार्थं प्रत्ययग्रहणस्य प्रयोजनं प्रत्ययलोपे प्रत्ययलक्षणं प्रत्ययस्य लुक्सलोपः इति सूत्रे संजातम्। इत्थं भूयान् विचारः भगवता भाष्यकारेण अत्र विहितः। यतोहि एतस्यापि सूत्रस्य व्याख्यानं सम्पन्नम्, अतः अत्रैव विरम्यते। सर्वेभ्यो नमः। जयतु संस्कृतं, जयतु भारतम्।